श्रीशिवपञ्चाक्षरनक्षत्रमाला स्तोत्रम्। त्र्यक्षदीनसत्कृपाकटाक्षते नमः शिवाय। दक्षसप्ततन्तुनाशदक्षते नमः शिवाय। ऋक्षराजभानुपावकाक्षते नमः शिवाय। रक्ष मां प्रपन्नमात्र रक्षते नमः शिवाय। न्यङ्कुपाणये शिवङ्कराय ते नमः शिवाय। सङ्कटाब्धितीर्णकिङ्कराय ते नमः शिवाय। कङ्कभीषिताभयङ्कराय ते नमः शिवाय। पङ्कजाननाय शङ्कराय ते नमः शिवाय। कर्मपाशनाशनीलकण्ठते नमः शिवाय। शर्मदाय वर्यभस्मकण्ठते नमः शिवाय। निर्ममर्षिसेवितोपकण्ठते नमः शिवाय। कुर्महे न तीर्णमद्विकुण्ठते नमः शिवाय। विष्टपाधिपाय नम्रविष्णवे नमः शिवाय। शिष्टविप्रहृद्गुहाचरिष्णवे नमः शिवाय। इष्टवस्तुनित्यतुष्टजिष्णवे नमः शिवाय। कष्टनाशनाय लोकजिष्णवे नमः शिवाय। अप्रमेयदिव्यसुप्रभावते नमः शिवाय। सत्प्रपन्नरक्षणस्वभावते नमः शिवाय। स्वप्रकाशनिस्तुलानुभावते नमः शिवाय। विप्रडिम्भदर्शितार्द्रभावते नमः शिवाय। सेवकाय मे मृडप्रसीदते नमः शिवाय। भावलभ्यतावकप्रसादते नमः शिवाय। पावकाक्षदेवपूज्यपादते नमः शिवाय। तावकाङ्घ्रिभक्तदत्तमोदते नमः शिवाय। भुक्तिमुक्तिदिव्यभोगदायिने नमः शिवाय। शक्तिकल्पितप्रपञ्चभागिने नमः शिवाय। भक्तसङ्कटापहारयोगिने नमः शिवाय। युक्तसन्मनःसरोजयोगिने नमः शिवाय। अन्तकान्तकाय पापहारिणे नमः शिवाय। शन्तमाय दन्तिचर्मधारिणे नमः शिवाय। सन्तताश्रितव्यथाविदारिणे नमः शिवाय। जन्तुजातनित्यसौख्यकारिणे नमः शिवाय। शूलिने नमो नमः कपालिने नमः शिवाय। पालिने विरिञ्चिमुण्डमालिने नमः शिवाय। लीलिने विशेषरुण्डमालिने नमः शिवाय। शीलिने नमः प्रपुण्यशालिने नमः शिवाय। शिवपञ्चाक्षरमुद्रां चतुष्पदोल्लासपद्यमणिघटितां नक्षत्रमालिकामिह दधदुपकण्ठं नरो भवेत् सोमः। इति श्रीमत्परमहंसपरिव्रजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ शिवपञ्चाक्षरनक्षत्रमालास्तोत्रं सम्पूर्णम्।